अस्मद्गुरुभ्यो नमः। अस्मत्परमगुरुभ्यो नमः। अस्मत्सर्वगुरुभ्यो नमः। श्रीमते रामानुजाय नमः। अस्मद्गुरुपरम्परायै नमो नमः। धर्मात्मजं धर्मभुवं धर्मज्ञं धर्मकोविदं धर्मारिध्वान्ततरणिं श्रीकृष्णं प्रणमाम्यहं। वर्णिवेशरमणीयदर्शनं मन्दहासरुचिराननाम्बुजं पूजितं सुरनरोत्तमैर्मुदा नमहं विचिन्तये। ब्रह्मसूत्रभाष्यरत्ने तृतीयाध्याये तृतीये पादे ऊनविंशम् अधिकरणम् अन्तरत्वाधिकरणम्। अन्तराभूतग्रामवस्त्वात्मनो अन्यथा भेदानुपपत्तिरिति चेन्नोपदेशात् नोपदेशवत् व्यतिहारो विशिंशन्ति हि इतरवत् इति सूत्रद्वयात्मकम् इदम् अन्तरत्वाधिकरणम्। तत्रादौ पारायणम्। अन्तराशब्दः उभयप्रश्नभेदसूचकः। बृहदारण्यके यत्साक्षादपरोक्षात् ब्रह्म य आत्मा सर्वान्तरस्तम्मे व्याचक्ष्व इति उषस्थप्रश्ने प्रतिवचनमेवाम्मनायते यः प्राणेन प्राणिति सते आत्मा सर्वान्तरो यो अपानेनापानिति सते आत्मा सर्वान्तरः इत्याद्यतो अन्यदार्थम् इत्यन्तम्। तदनन्तरं यदेव साक्षादपरोक्षात् ब्रह्म य आत्मा सर्वान्तरस्तम्मे व्याचक्ष्व इति कहोलप्रश्ने तु प्रतिवचनमेव माम्नायते योषनाया पिपासे शोकं मोहं जरां मृत्युमत्येति एतं हैवमात्मानं विदित्वा इत्याद्यतोऽन्यदार्थम् इत्यन्तम्। इह उभयत्र विद्यैक्यन्न वा इति संशयः। तथा सति य आत्मेत्युषस्थप्रश्नो भूतग्रामवस्त्वात्मनोः देहवतः स्वकीयात्मनः सम्बन्धी प्रत्यगात्मविषयः इत्यर्थः। अन्यथा सः परमात्मविषयः इत्युक्तौ यः प्राणेन प्राणिति सते आत्मा यत्र प्रतिवचनविषयः प्रत्यगात्मेत्युक्ते विरोधात् कहोलप्रतिवचनविषयस्य अशनायाद्यतीतत्वहेतोः परमात्मनो भेदानुपपत्तिः इत्युभयप्रश्नवचनपक्षे विद्याभेदरूपा पूर्वपक्षशङ्कास्तीति चेत् तत्र सिद्धान्तयति नोपदेशवत् इति चेत् न उपदेशवत् इति। उभयत्र प्रश्नैकरूप्यात् नारायण एवात्र प्रश्नविषयः न प्रत्यगात्मा। प्रतिवचनगतं निरुपाधिकं प्राणनादिहेतुत्वम् अशनायाद्यतीतत्वप्रयोजकत्वञ्च तत्रैव समुपपद्यते सद्विद्योपदेशवत्। उपदेशवत् इत्युक्तं खलु, सद्विद्योपदेशवत्। प्रश्नप्रतिवचन आवृत्तिः एकविषया, प्रष्टृभेदो रूपभेदश्च न विद्याभेदावहः। तथा ह्याह व्यतिहारो विशिंशन्ति इतरवत्। अर्थैक्ये निश्चिते सति तयोरुभयोः प्रष्ट्रोः प्रतिवचनगतबुद्धिव्यतिहारः परस्परं कर्तव्यः। तथा हि उषस्तेन अपि अशनाप्रभृत्यतीतत्वधीः कार्या
तथा कहोलेनापि प्राणनादिति हेतुत्वादिधीः कार्यया उभयत्र गतानि हि वाक्यानि नारायणं विशिंशन्ति इतरवत् यथा इतरत्र सद्विद्यायाम् एकस्यैव प्रश्नप्रतिवचनगतत्वं तद्वत् अतो न विद्याभेदः। बृहदारण्यके एवञ्च बृहदारण्यके एव अपरत्र कहोलप्रश्नः, एकत्र उषस्थप्रश्नः अपरत्र कहोलप्रश्नः, तयोः द्वयोः अपि प्रश्नः एवञ्च प्रतिवचनम् उभयमपि आयाति। एकत्र कथमपि परमात्मविषयकप्रश्नः अतः तद्विषयकमेव प्रत्युत्तरम् इति अन्वयपुरस्सरम् उपपादयितुं शक्यते। अपरत्र तु अशनाया पिपासादीनाम् उक्तत्वात् तदशनाया पिपासादिकं जीवस्य कृते एव सम्भवति, सशरीरस्य पाञ्चभौतिकस्य देहस्य देहविशिष्टस्य एतस्यैव सम्भवति। अतः तद्विषयक एव प्रश्नः तत्र। अतः एकः परमात्मविषयकः अपरः जीवात्मविषयकः इति उभयोः प्रश्नयोः अपि भेदात् प्रत्युत्तरमपि भिन्नभिन्नविषयकमेव इति कृत्वा अनयोः द्वयोः अपि विद्याभेदः खलु वक्तव्यः इति आशङ्कितुः आशयः। परन्तु उभयत्रापि परमात्मा एव विषयः इत्येवं रूपेण स्पष्टरूपेण अन्वयं प्रदर्श्य परमात्मविषयकत्वमेव प्रतिपाद्य नारायण एव अत्र आशङ्कितः, तद्विषयकमेव प्रत्युत्तरमपि, अतः अनयोः द्वयोः विद्याभेदो नास्ति, एकविद्यात्वमेव। एवं तयोः द्वयोः प्रश्नयोः विषये अपि उभयत्र व्यतिहारः अपि कर्तव्यः इत्येवमपि प्रदर्श्य तदाधारेण सद्विद्यायाः दृष्टान्तमुपादाय तत्रापि यथा व्यतिहारः क्रियते तद्वदत्रापि व्यतिहारः कार्यः, तत्कृते च उभयोः समानत्वत् एकविषयकत्वमेव इत्येवं रूपेण सिद्धान्तितं भवति इति सिद्धान्तिनः आशयः। तदत्र उपपादयति। अत्र अन्तरा भूतग्रामवस्त्वात्मनः अन्यथा भेदानुपपत्तिः इति चेत् इत्येतावत्पर्यन्तं पूर्वः पक्षः। उपदेशवत् इति सद्विद्योपदेशवत् इति दृष्टान्तम् उपादाय अत्र विद्याभेदो भेद उपपत्तिः नास्ति इति दर्शयति। कथमिति आलोकयामः। अत्र अन्तराशब्दः अस्ति। अन्तराशब्दः अन्तरा इति चेत् मध्ये इत्यर्थः। अन्तरा मध्ये इति चेत् अन्तरा इति मध्यार्थकम् इदम् एकम् अव्ययम् अन्तरा इति। तत्र उभयोः प्रश्नयोः भेदं सूचयति। अन्तरा अनयोः द्वयोः आन्तर्यस्य सत्त्वात् मध्ये अन्तरे मध्ये किं वर्तते, भेदसूचना वर्तते। अतः विद्याभेदः कयोः तदग्रे उपपादयति। उभयप्रश्नभेदसूचकः उभयोः उषस्थकहलयोः द्वयोः कहोलयोः द्वयोः प्रश्नयोः मध्ये भेदं सूचयति। अन्तरा इत्याकारकम् अव्ययं सूत्रगतं पदम् इत्यर्थः। तत्र किं वाक्यं बृहदारण्यके, यत् साक्षादपरोक्षात् ब्रह्म य आत्मा सर्वान्तरः तम्मे व्याचक्ष्वा इति उषस्थः प्रश्नं करोति स्वगुरुम् आचार्यम्।
ब्रह्म यद्वर्तते तत् मे व्याचक्ष्व यच्च ब्रह्म सर्वान्तरं यच्च ब्रह्म आत्मा यच्च ब्रह्म साक्षात् शब्दवाच्यमपि अपरोक्षमपि नाम प्रत्यक्षमपि भवति अपरोक्षमपि भवति तत्तादृशं परं ब्रह्म तत्त्वमित्याकारकं सर्वस्यापि आत्मत्वेन रूपेण विद्यमानं यत् सर्वस्यापि अन्तर्यामि रूपेण विद्यमानं च वर्तते तन्मे व्याचक्ष्व इति वदति। तत् प्रत्यक्षरूपेणापि मत्कृते अवगतं भवेत् परोक्षरूपेणापि मत्कृते साक्षात्कृतं भवेत् आत्मत्वेन रूपेण सर्वान्तर्यामित्वेन रूपेणापि मत्कृते अवगतं भवेत् तत्तादृशं परं ब्रह्म मत्कृते उपदिशस्व व्याचक्ष्व इति उषस्थः प्रश्नं करोति। तत्कृते प्रतिवचनमेव मां नायते किमिति साधारणरूपेण वदति यः प्राणेन प्राणिति स ते आत्मा यः प्राणिति केन प्राणेन त्वं चिन्तयति अहमेव प्राणनं कुर्वन्नस्मि इति परन्तु त्वं भवान् न प्राणिति अपि तु यः प्राणिति नाम यस्य कारणेन तव उच्छ्वासनिश्वासादिकं चलति प्राणनकार्यं चलति यः प्राणेन प्राणिति सः ते आत्मा प्राणवायुः यत्र क्वापि वर्तते तं तत्र आनयति तम् आनाय्य अत्र अन्तः प्रवेशयति बहिर्निष्क्रामयति तदाधारेण त्वं प्राणिति भवान् प्राणिति अतः यः प्राणिति प्राणेन प्राणिति सः ते आत्मा यः प्राणनकार्यं करोति स एव तव आत्मा यः तव आत्मा स एव सर्वेषामपि आत्मा अतः स एव सर्वान्तरः ते आत्मा एव सर्वान्तरः अपि यदि प्राणनेन न ज्ञातं प्राणापानव्यानसमानरूपेण विद्यमानपञ्चप्राणाः तत्र अपानं करोति अपानं निर्गच्छति तर्हि यः अपानेन अपानिति स ते आत्मा स सर्वान्तरः न ज्ञायते चेत् भुक्तमन्नं सर्वं समानं करोति यः समानेन समानिति स ते आत्मा सर्वान्तरः प्राणापाने यः व्यानेन व्यानिति अस्माकम् आपादशिरोपर्यन्तं विद्यमान सूक्ष्मनरतन्त्वादिषु सर्वत्रापि रसादिकं निखिलं यद्यदपेक्षितं यद्यद् नरनाडीनां कृते तत्सर्वमपि प्रापयति कथं वितननाद्व्यानः सर्वशरीरे विततं तस्य वायुविशेषस्य प्रेशर् यद्वर्तते तदाधारेणैव नरनाड्यादिषु सर्वत्रापि अतिसूक्ष्मातिसूक्ष्मेष्वपि व्यापृतिः व्याप्तिः सञ्चलनं गमनागमनं सर्वं भवति यदि तत् स्थगितं भवति तर्हि तत्स्थानीयं नरनाड्यादिकं स्थगितं भवति अतः तदङ्गं कार्यं न करोति अन्ततो गत्वा शरीरमेव कार्यं न करोति यावत्पर्यन्तं व्यानितं भवति तावत्पर्यन्तं तच्चलति अतः यः व्यानेन व्यानिति स ते आत्मा अन्तर्याम्यमृतः स ते सर्वान्तरः अपि यः अपानेन व्यानिति स ते आत्मा सः एव सर्वान्तरः प्रश्नः आसीत्
यः आत्मा सर्वान्तरः तं मे व्याचक्ष्व ब्रह्मशब्देन वाच्यमानमिति तदेव ब्रह्म इत्येवं रूपेण उत्तरयति सः प्रत्युत्तरयति इत्याद्यतो अन्यदार्थम् इत्याद्यतो अन्यदार्थम् इतः अन्यत् किमपि तद् भवितुमेव नार्हति एतदेव तत् परं ब्रह्म इत्याकारकं परं ब्रह्म इत्याकारकं तव एतत् कार्यं सर्वं चलति सर्वेषाम् अन्तररूपेण वर्तते सर्वत्रापि व्याप्य विद्यमानमस्ति खलु तदेव इतः अन्यत् किमपि वर्तते इत्येवं रूपेण मा भावय इत्यन्तं सः उपदिशति। तदनन्तरं कहोलः अपि पृच्छति यदेव साक्षात् अपरोक्षात् ब्रह्म इत्येव तत्रापि यः आत्मा सर्वान्तरः तं मे व्याचक्ष्व इत्येव वदति परन्तु तत्र ब्रह्म इत्येव वदते। कहोलप्रश्नस्य कृते प्रतिवचनं वदति प्रतिवचनसन्दर्भे यो अशनाया पिपासे शोकं मोहं जरां मृत्युमत्येति अशनाया पिपासे अत्येति शोकमत्येति मोहमत्येति जरामत्येति तं हैव आत्मानं विदित्वा तत्तादृशमेव आत्मानं विदित्वा यत् तत्तादृशमेव आत्मानं विदित्वा इत्याद्यतो अन्यदार्थम् इत्यन्तं तत्रापि समानरूपेणैव प्रत्युत्तरम्। प्रश्नेऽपि ब्रह्मशब्दः अस्ति उत्तर उपपादनसन्दर्भेऽपि आत्मशब्दः अपि वर्तते तमेवैवम् आत्मानं विदित्वा इत्यस्ति ततो इतः अन्यत् किमपि ब्रह्म आत्मा इत्याकारकं न भवितुमर्हति इत्येतदपि वर्तते। केवलं सर्वान्तरविषयकः तत्र प्रश्नः अपि नास्ति उत्तरमपि नास्ति सर्वान्तरविषयकः प्रश्नः अस्ति परन्तु उत्तरे नास्ति। इह उभयत्र विद्यैक्यम् अस्ति न वा इति संशयः साधारणः आपाततः संशयः। तथा सति य आत्मा इत्युषस्तप्रश्नः भूतग्रामवस्त्वात्मनः देहवतः स्वकीयात्मनः तत्र पश्यन्तु स्वकीयात्मनः सम्बन्धी प्रत्यगात्मविषयः इत्यर्थः। तत्र उषस्थप्रश्नः अस्ति उषस्थप्रश्ने यः आत्मा सर्वान्तरः इत्येवं रूपेणैव पृच्छति तत्र भूतग्रामवस्त्वात्मनः देहवतः स्वकीयात्मनः प्रश्नः आत्मनः प्रश्नः कस्य स्वकीयात्मनः प्रश्नः स्वकीयात्मनः प्रश्नः इति चेत् जीवस्य इत्यर्थः तत्सम्बन्धी इति चेत् प्रत्यगात्मविषयः एव भवति प्रश्नः। अन्यथा सः परमात्मविषयः इत्युक्तौ यः प्राणेन प्राणिति सते आत्मा इति न भवेत् इति यत्र प्रतिवचनविषयः प्रत्यगात्मेत्युक्ते विरोधात् कहोलप्रतिवचनविषयस्य अशनायाद्यतीतत्वहेतोः मया पूर्वमुक्तं तत् किञ्चित् भिन्नम् अभूत्। अत्र स्पष्टरूपेण वदति अशनाया पिपासा इत्युक्तं तत्तु जीवस्य कृते भवति सशरीरस्य कृते परन्तु अशनाया पिपासादि अतीतः कः इत्येवं रूपेणैव प्रश्नः। यः अत्येति मृत्युमत्येति मोहमत्येति शोकमत्येति अशनाया पिपासामत्येति तो अत्येति इति चेत् तदानीं तद् अत्ययः परमात्मनः कृते भवति जीवस्य कृते न। अतः द्वितीयः प्रश्नः परमात्मविषयकः इत्येवं रूपेण स्पष्टरूपेण उपपादयितुं शक्यते। प्रथमप्रश्ने प्राणापानव्यानसमानविषयस्यैव विद्यमानत्वात् यः प्राणेन प्राणिति यः अपानेन अपानिति यः व्यानेन व्यानिति इत्येवं रूपेण उक्तत्वात् प्राणेन प्राणनम् अपानेन व्याननम् अपानेन अपाननं व्यानेन व्याननम् इत्याकारकं तु
जीवस्य कृते एव खलु भवति, भूतग्रामवस्तुनः एव खलु भवति। भूतग्रामवस्तुनः इति चेत् कोऽर्थः? पाञ्चभौतिकस्य देहविशिष्टस्य एतस्य आत्मनः जीवस्यैव खलु भवति। अतः प्रथमप्रश्नः जीवविषयकः, द्वितीयः प्रश्नः अतीतत्वप्रोक्तत्वात् कथनात् परमात्मविषयकः। अतः स्पष्टयन्ति प्रत्यगात्मविषयः एव, अन्यथा सः परमात्मविषयः इत्युक्तौ यदि परमात्मविषयः इति भवति, यः प्राणेन प्राणिति सते आत्मा इति प्रतिवचनविषयः प्रत्यगात्मा इत्युक्ते इत्युक्ते विरोधो भवति। अतः कहोलप्रतिवचनविषयस्य अशनायाद्यतीतत्वहेतोः कहोलप्रतिवचनविषये किमस्ति? अशनायापिपासाद्यतीतत्वं, जरातीतत्वं, मृत्योत्ययः, मोहातीतत्वम् इत्यादिकं प्रोक्तम्। अतः परमात्मनः एव विषयकः प्रश्नः। तत्र परमात्मनो भेद अनुपपत्तिः यदि उभयं समानमिति स्यात् तर्हि भिन्नता उपपद्यते न, भेद अनुपपत्तिः। इदानीं तु अत्र भेदः उपपद्यते, मोह अतीतत्वम् इत्यादिना, तत्र तु प्राणिति इत्येवं रूपेण उपपादनम्। अतः एव उभयप्रश्नः अपि भिन्नभिन्नविषयकः एव प्रश्नः। शिष्यस्तु एकस्यैव, एकस्य शिष्यौ एकः एवं प्रश्नं करोति, अपरः एवं प्रश्नं करोति। एकस्य प्रश्ने जीवात्मा विषयः, अपरस्य प्रश्ने परमात्मा विषयः। यदि तद्विषयकः एव स्यात् एवं रूपेण प्रश्नः नोपपद्येत। प्रश्ने भेद अनुपपत्तिः यदि एवं स्यात् तर्हि भेद अनुपपत्तिः। भेद उपपत्तिः वर्तते, अतः प्रश्नं भिन्नविषयकम्, उत्तरमपि भिन्नविषयकमेव। अतः विद्या भिद्यते इत्येवं रूपेण जिज्ञासितुः आशंका। भेद अनुपपत्तिः इति प्रश्नवचनपक्षे उभयप्रश्नवचनपक्षे विद्याभेदरूपा पूर्वपक्षशङ्का अस्ति। तादृशशङ्का अस्ति इत्येवं रूपेण उच्यते चेत् भेद अनुपपत्तिः, अतः भेदः अस्ति, विद्याभेदशङ्का अस्ति इति चेत् न उपदेशात् तत्र सिद्धान्तयति न इति। कुतः? उपदेशवत् इति। उभयत्र प्रश्नैकरूप्यात् नारायण एव अत्र प्रश्नविषयः, न प्रत्यगात्मा प्रश्नविषयः, नाम परमात्मा एव। तर्हि प्रतिवचनगतं निरुपाधिकं प्राणनादिहेतुत्वम् अशनायाद्यतीतत्वप्रयोजकत्वञ्च तत्रैव समुपपद्यते। यः प्राणेन प्राणिति, यः अपानेन अपानिति इति चेत् जीवः अपानेन अपानिति इत्यपि न, जीवः प्राणेन प्राणिति इत्यपि न। प्राणेन प्राणनकार्यमपि स एव प्राणान्तर्यामि, प्राणवायुवन्तर्यामि भूत्वा निर्धारयति, करोति। अपानान्तर्यामि भूत्वा तदपि सः एव करोति। अतः तत्रापि जीवम् उद्दिश्य उच्यमानं नास्ति। अन्यथा अग्रे सर्वान्तरत्वम्, आत्मत्वम् इत्यादिकं विरुध्यते। ततोप्यतिशायितरूपेण ब्रह्मशब्दवाच्यत्वमपि निरुपाधिकं ब्रह्मशब्दवाच्यत्वं परमात्मनि एव सम्भवति। एवञ्च 32 ब्रह्मविद्यासु सर्वत्रापि विषयः परमात्मा एव, न प्रत्यगात्मा। अतः सर्वथा तत् न योग्यम्। अतः स्पष्टयन्ति प्राणनादिहेतुत्वम्
अशनायाद्यतीतत्वप्रयोजकत्वञ्च प्राणनादिहेतुत्वमपि तस्यैव अशनायाद्यतीतत्वमपि तस्यैव तत्रैव समुपपद्यते कुत्र नारायणे एव समुपपद्यते कथं सद्विद्योपदेशवत् उपदेशवत् प्रश्नप्रतिवचन आवृत्तिः एकविषया एकः प्रश्नः एवञ्च तस्य प्रतिवचनम् उभयमपि एकविषयकमेव नाम नारायणविषयकमेव परमात्मविषयकमेव प्रत्यगात्मविषयकमेकं परमात्मविषयकमेकम् अपरम् इत्येवं रूपेण नास्ति कुतः यदेव स्पष्टयति विषया प्रष्टृभेदः रूपभेदश्च विद्याभेदावहः प्रष्टा भिन्नः एवञ्च प्रष्टुः प्रश्ने रूपं भिद्यते प्रश्नप्रकारः भिन्नभिन्नरीत्या भवति यः प्राणेन प्राणिति इत्येवं रूपेण पृच्छति एषः मोहाद्यतीतं किं वर्तते इत्येवं रूपेण तद् अतीतं परं ब्रह्म किम् इत्येवं रूपेण प्रश्नं करोति अतः प्रश्नरूपे भेदोऽस्ति प्रष्टरिभेदः अस्ति न तु प्रश्ने भेदः प्रश्नस्तु एकविषयकः एव प्रश्नप्रकारः एव केवलं भिद्यते इत्यर्थः इति तथा ह्यः व्यतिहारो विशिंशन्तिः इतरवत् अर्थैक्यं निश्चितं चेत् यदि नारायणः एव अत्र प्रष्टा विषयः इति निश्चितं चेत् तदानीं व्यतिहारः अपि कर्तुं शक्यते एकस्य अपरत्र अपरस्य अत्र इत्येवं रूपेण इतरथा अपि कर्तुं शक्यते तयोरुभयोः प्रष्टोः प्रतिवचनगतबुद्धिव्यवहारः परस्परं कर्तव्यः व्यतिहारः परस्परं कर्तव्यः कथम् उषस्तेनापि अशनप्रभृत्यतीतत्वधीः कार्य उषस्तः अपि पृच्छति अशनायाद्यतीतं तद्वस्तु किम् इत्येवं रूपेण एषः कहोलः अपि पृच्छति प्राणेन प्राणिति अपानेन किमस्ति प्राणेन प्राणिति अपानेन अपानिति इत्याकारकरूपेण विद्यमानं तद्वस्तु किम् इत्येवं रूपेण अतः प्रश्नप्रतिवचनयोः व्यतिहारः अपि कार्यः उषस्तेनापि अशनाप्रभृत्यतीतत्वधीः कार्या तथा कहोलेनापि प्राणादिहेतुत्वधीः प्राणादीनां हेतुः कः प्राणेन प्राणिति कः अपानेन अपानिति कः व्यानेन व्यानिति कः इत्येवं रूपेण तस्यापि प्रश्नः एवं रूपेण भवति अतः प्रश्नः उभयत्रापि व्यतिहारः कार्यः कदा यदा प्रश्नविषयः एकः एव इति निश्चयः भवति तदानीं स्पष्टं भवति नारायणविषयकः एव प्रश्नः इति नाम परमात्मविषयकः एव प्रश्नः इति उभयत्र गतानि हि वाक्यानि कं विशिंशन्ति विस्तारयन्ति स्पष्टयन्ति इति चेत् नारायणमेव विशिंशन्ति इतरवत् सद्विद्यायां यथा तथा सद्विद्यायाम् एकस्यैव प्रश्नप्रतिवचनादिकं यद् तदेतद् एकमेव अद्वितीयं परं ब्रह्म इत्येवं रूपेण उच्यमानं भवति तदानीं प्रश्नः भिन्नभिन्नरीत्या एकत्रैव भवति परन्तु उत्तरं तु एकमेव किं तत् सच्छब्दवाच्यम् आदितत्वं यत् कारणानामपि कारणरूपेण विद्यमानं वर्तते यस्माच्च इदं निखिलं प्रपञ्चं जगत् विसृष्टं भवति यच्च तत्त्वं स्वयम् अहमेव बहुभवामि इत्येवं रूपेण सङ्कल्पं करोति तदेव इति खलु उच्चारयति प्रत्युत्तरमपि अतः प्रश्नः भिन्नभिन्नरीत्या भवितुमर्हति उत्तरं तु एकविषयकमेव एकविषयकम् उत्तरम् इत्येवं रूपेण विनिर्णयं कृत्वा तदाधारेण प्रश्नः अपि एकविषयकः एव अतः अनयोर्मध्ये विद्याभेदः नास्ति अतः सद्विद्याभेद्यां यथा
अन्यत्र अन्यत्र उच्यमानमपि सद्विद्यारूपमेव भवति, एकमेव भवति, एकविद्याविषयकमेव भवति। तद्वदेव अत्रापि एकविद्याविषयकमेव, अतः उभयत्रापि विद्याभेदः नास्ति। प्रश्नविषये प्रष्टा भिन्नः एवञ्च प्रश्नप्रकारः एव भिन्नः इत्यर्थः इति अन्तराभूतग्रामवस्त्वात्मनोऽन्यथा भेदानुपपत्तिरिति चेन्नोपदेशवत् व्यतिहारो विशिंशन्तिः तरवत् इति सूत्रद्वयात्मकम् इदम् अन्तरत्वाधिकरणं सम्पूर्णम्। अग्रे सत्याद्यधिकरणम्। सैव हि सत्यादयः एवं कामादीतरत्र तत्र चायनादिभ्यः इति तदपि सूत्रद्वयात्मकमधिकरणं। तत् अग्रिमे वर्गे आलोकयामः। एक सूत्रात्मकम्। अच्छा, कामाद्यधिकरणम् एकसूत्रात्मकम्। ओ समीचीनं, तर्हि पश्यामः। सत्याद्यधिकरणम्। हाँ, तदादौ पारायणं। सैव हि सत्यादयः यद्दृष्टान्तेन पूर्वाधिकरणनिर्णयः तत्रापि सद्विद्यायां संशयः भिन्नेयमभिन्ना वा इति प्रष्टश्रुतिदर्शनात् प्रतिवचनभेददर्शनेन प्रत्यावृत्तिभेदात् सा भिन्नेति प्राप्ते ब्रूमः न भिन्नेयं सद्विद्या। सेयं देवतैक्षता इति प्रस्तुतायाः एव हरिदेवतायाः प्रष्टप्रतिवचनेष्वनुवृत्तेः यतस्तत् सत्यं स आत्मा तत्त्वमसि इति पुनः पुनः सत्यादीनाम् आवृत्तिर्गम्यते। अतः वस्त्वैक्यात् अभिन्नेयं विद्या। पूर्वाधिकरणमेव दृष्टान्तः। सैव हि सत्यादयः, सा एव हि सत्यादयः। सद्विद्यायामपि सद्विद्यायाम् एवम् अन्यत्रापि इति बहुत्र एतादृशप्रश्नः भवति इति कृत्वा तत्रत्यमपि संशयादिकम् अत्रैव परिहृत्य दर्शयति। तत्रापि सद्विद्यायां संशयः किमिति संशयः? भिन्नेयम् अभिन्ना वा इति संशयः। एषा भिन्ना विद्या अथवा अभिन्ना विद्या समाना विद्या इति। कुतः? प्रश्नश्रुतिदर्शनात्, प्रतिवचनभेददर्शनेन, प्रत्यावृत्तिभेदात्। प्रतिवचने भेदः दृश्यते, प्रश्नः श्रूयते, भिन्नरीत्या श्रूयते, प्रतिवचनमपि श्रूयते, प्रतिवचनेपि भेदः दृश्यते। एवञ्च यत्र यत्र सद्विषयकप्रश्नः आयाति तत्र तत्र सर्वत्रापि भिन्न भिन्न आवृत्तिः भवति। यदि भिन्न भिन्न आवृत्तिः भवति तर्हि भेदः अस्त्येव इति खलु अर्थः। अतः विद्या भिन्ना इति आपाततः प्रश्ने आगते, संशये आगते ब्रूमः न भिन्ना सद्विद्या। सद्विद्या सर्वत्रापि एका एव। सद्विद्या इति चेत् सच्छब्दवाच्यविषयकविद्या। सदेव सौम्य इदमग्र आसीत्, सदेवेदमृतमासीत् इति भिन्नभिन्नरीत्या आयाति सर्वत्रापि। सेयं तत् कथमुच्यते? छान्दोग्ये स्पष्टरूपेण सा इयं देवता ऐक्षता। सा इयं देवता, सा एव इयं देवता ऐक्षता, इच्छामकुरुता, सङ्कल्पमकुरुता। तदैक्षत बहुस्यां प्रजाये येति इत्येकत्र आयाति। अन्यत्र तदैच्छत् बहुभवेयमिति इत्यायाति। एकत्र सा इयं देवता ऐक्षता इत्यायाति।
सा इयम् इति चेत् तदानीं तत्र स्पष्टरूपेण ज्ञायते प्रत्यभिज्ञा। सा इयं या पूर्वं प्रोक्ता सा एव इयं, या पूर्वं प्रोक्ता तदैक्षता बहुस्यां प्रजायेया इत्यत्र सा एव इयं का देवता, सा किमिति ऐक्षता सङ्कल्पमकुरुत इत्येवं रूपेण श्रुतिवाक्यं यत् स्पष्टरूपेण प्रत्यभिज्ञा पुरस्सरम् इदं स्पष्टयति, अतः भिन्नभिन्नस्थाने उच्यमानं तत् सद्विद्यारूपेण विद्यमानं तत् भिन्नं न भवति, एकमेव भवति इति ज्ञापयति। अतः स्पष्टयति न भिन्ना इयं सद्विद्या इति प्रस्तुतायाः एव हरिदेवतायाः, देवता का अत्र हरिरेव देवता, परमपुरुषः नारायणः एव देवता। अतः हरिदेवतायाः प्रश्नप्रतिवचनेषु सर्वत्रापि अनुवृत्तेः वारं वारम् आवृत्तिः भवति। सा ऐक्षता तदैक्षता तदेव अकुरुत इत्यादिरूपेण आयाति, परन्तु देवता एव आयाति, हरिदेवता एव वारं वारम् आयाति। अतः अनुवृत्तेः तस्यैव विद्यमानत्वात् यतः तत्सत्यम् अग्रे किम् उच्यते, यत् तत्रापि तत्सत्यं स आत्मा तत्त्वमसि इत्यादिरूपेण सर्वत्रापि तदेव परं ब्रह्मतत्त्वं नारायणतत्त्वं हरितत्त्वं देवतातत्त्वं यत् सङ्कल्पमकुरुत इत्येवं रूपेण प्रोक्तं तदेव उपादाय तमेव सत्यशब्देनापि वदति, आत्मशब्देनापि उपपादयति, तमेव तत्त्वमसि इत्यादि वाक्यैः अपि परमतत्त्वत्वेन रूपेणापि उपपादनं करोति। अतः पुनः पुनः सत्यादिशब्दैः आवर्तनात् सा एव हि, सा एव अन्या न, नाम सद्विद्या एव भिन्ना न इत्यर्थः। एतत् पुनः पुनः सत्यादीनाम् आवृत्तिः तत्र गम्यते ज्ञायते। अतः वस्तु तु एकमेव। किं वस्तु? सच्छब्दवाक्यं तत् परं ब्रह्म वस्तु एकमेव। वस्तुनः ऐक्यात् विद्या भिन्ना न भवति, एका एव भवति। सद्विद्या सर्वत्रापि विद्यमाना एका एव। अतः भिन्नविद्यात्वं तत्र सर्वत्रापि नैव कदापि शङ्कनीयं। यथा पूर्वत्र अधिकरणे प्रोक्ते विषये शङ्का न कुर्वीत, तद्वदेव एतस्मिन् विषये अपि शङ्का न कार्या। तत्र दृष्टान्तरूपेण सद्विद्या उपाहिता, अत्र पूर्ववत् इत्येवं रूपेण पूर्वविद्यामेव पूर्वप्रोक्त अधिकरणविषयमेव दृष्टान्तरूपेण उपादाय तद्वत् अत्रापि सद्विद्यायामपि एवं रूपेण भिन्नविषयत्वम् इत्येवं रूपेण न मन्तव्यम् इति स्पष्टयति। अग्रे कामादीतरत्र इतरत्र तत्र च आयनादिभ्यः इति आदराधिकरणं नै कामाद्यधिकरणम् एकसूत्रात्मकं तदपि, परन्तु अग्रे किञ्चित् विस्तृतं वर्तते। इदमालोक्य पूरयामः वा? समयोऽस्ति वा? तत्र गन्तव्यमापतति, पश्यामः। तदत्र पारायणं भवत्समीपे समयः अस्ति खलु? छान्दोग्ये वाजसनेयशाखायाञ्च दहरविद्या श्रुता सेयमभिन्ना भिन्ना वा इति संशये पूर्वः पक्षः। यदिदमस्मिन् ब्रह्मपुरे दहरं पुण्डरीकं वेश्म दहरोऽस्मिन् अन्तर आकाशः इत्यारभ्य दहराकाशशब्दोक्तस्य दहरपुण्डरीकवर्तिनः अपहरपाप्पत्वादिगुणाष्टकं मुख्यमाम्नातं वाजसनेयशाखायां य एषो अन्तर्हृदय आकाशः तस्मिन् शेते सर्वस्य वशी सर्वस्येशानः सर्वस्याधिपतिः सर्वमिदं प्रशास्ति इति वशित्वादयो धर्माः प्रदर्शिताः।
कदुपोड्रि इति उभयत्र उपास्यस्य धर्मिणः परमात्मनः एकत्र आकाशशब्दवाच्यत्वम् इतरत्र च आकाशे शयानत्वम् एवं तस्य रूपभेदाच्च विद्या भिन्ना इति प्राप्ते सिद्धान्तं ब्रूमः। तत्र वाजसनेयशाखायाम् आकाशशयानस्य दिव्यमूर्तेः परमात्मनः चिदाकाशशरीरतया यस्य आकाशशरीरम् इति श्रुतत्वात् इतरत्र छान्दोग्ये शरीरशरीरिणोः विवक्षान्यायतः आकाशरूपतया श्रुतत्वाच्च पुण्डरीकायतनादिभ्यो विद्यैक्यमेव। अतः सत्यकामादिगुणजातं सर्वत्रोपसंहार्यं छान्दोग्यगत अपहतपाप्मत्वादयो वाजिशाखागताः वशित्वादयश्च सर्वे एते गुणाः दहरविद्यायां दिव्यमनोहरमङ्गलमूर्तेः नारायणस्य अनुसन्धेयाः ननु इति अग्रे। छान्दोग्रे वाजसनेयशाखायां दहरविद्या श्रुता। सा दहरविद्या भिन्ना अभिन्ना वा इति प्रश्नः। कुत्र छान्दोग्येऽपि श्रुता एवञ्च बृहदारण्यके अपि श्रुता। तत्र छान्दोग्ये सामवेदशाखा एवञ्च बृहदारण्यके वाजसनेयशाखा, वाजिमाध्यन्दिनी शाखा अथवा वाजि काण्वशाखा या कापि भवतु, उभयत्रापि अस्ति। तत्र यदिदमस्मिन् दहरं पुण्डरीकं वेश्म, दहरोऽस्मिन् अंतर आकाशः। अस्मिन् ब्रह्मपुरे पुण्डरीकं वेश्म, वेश्म नाम गृहं, पुण्डरीकं वेश्म पद्मनिलयम् इत्यर्थः। तस्मिन् यदन्तः तत्र यः आकाशः वर्तते, अवकाशः वर्तते, दिव्यः आकाशः वर्तते, तस्मिन् यदन्तः वेश्म दहरः, अस्मिन् अन्त सः दहरः एव आकाशः यः अन्तः वर्तते। सः दहरः कः इति चेत् दहरशब्दवाच्यः परमपुरुषः। सूक्ष्मातिसूक्ष्म आकाशविशेषवाचकः शब्दः सः दहरः। दिव्य आकाशविषयकः तेन दहरशब्देन उच्यमानः कः इति चेत् परमपुरुषः। अतः दहराकाशशब्दवाच्यं परं ब्रह्म। दहराकाशशब्दवाच्यं परं ब्रह्म इति यत्र निगद्य प्रतिपाद्य अनुसन्धानपुरस्सरं परमपुरुषस्य उपासनं प्रतिपाद्यते सा विद्या दहरविद्या। तत्र दहराकाशशब्दोक्तस्य दहरपुण्डरीकवर्तिनः पुण्डरीके विद्यमानस्य कस्य परमात्मनः सः कीदृशः अपहतपाप्मत्वादिगुणाष्टकयुक्तः। अपहतपाप्मा विजरो विमृत्युर्विशोको विजिघत्सो अपिपासो सत्यकामः सत्यसङ्कल्पः इत्यादि गुणाष्टकविशिष्टः सः परमपुरुषः। तत्तादृश अपहतपाप्मत्वादिगुणाष्टकं मुख्यम् आम्नातं प्रोक्तम् इत्यर्थः। पुण्डरीकवर्तिनः एतद्गुणादिकं तत्र आम्नातम् अभिहितम्। एवमेव वाजसेनीशाखायां कुत्र बृहदारण्यके य एषो अन्तर्हृदयः आकाशः इत्युच्यते, दहराकाशः इति नोच्यते। तस्मिन् आकाशे शेते इत्येवं रूपेण वदति, शयनं करोति आकाशे इति। यः शेते सः सर्वस्य वशी, सर्वस्य ईशानः, सर्वस्य अधिपतिः, सर्वम् इदं प्रशास्ति। इदं पुरतः परिदृश्यमानं प्रपञ्चं जगत्
चेतनाचेतनात्मकं निखिलं जगत् प्रशास्ति प्रकर्षेण शासनं करोति। सः आकाशे यः शेते स एव सर्वस्य ईशानः वर्तते, सर्वस्य अधिपतिः अपि अस्ति अत एव इति पश्यन्तु। तत्र अपहतपाप्मत्वादिकं दहरशब्दवाच्ये परमात्मनि अभिहितम्। अत्र आकाशे शयाने परमपुरुषे सर्वस्य अधिपतित्वम् ईशितृत्वं सर्वस्य प्रशासनकर्तृत्वादिगुणादिकम् एतस्मिन् उपपादितम्। अतः स्पष्टयन्ति वशित्वादयो धर्माः अत्र वाजसनेयके प्रदर्शिताः इति। उभयत्र उपास्यस्य उपास्यं तत् आकाशं, तत्र दहरशब्देन उच्यमानं भवति, अत्र आकाशे शयानम् इत्येवं रूपेण उच्यमानं भवति। तस् दहरोऽस्मिन् अन्तर आकाशः तस्मिन् यदन्तस्तदन्वेष्टव्यं तद्गतगुणादिकं निखिलमपि अन्वेष्टव्यम् उपासनीयम् अपहतपाप्मत्वादिकम्। अत्र ईशितृत्वम् अधिपतित्वं यद् प्रशासितृत्वम् इत्यादिकम् इति उपपादयति इति। उभयत्र उपास्यस्य धर्मिणः परमात्मनः एकत्र आकाशशब्दवाच्यत्वम् अपरत्व यद् एकस्य आकाश इतरत्र च आकाशे शयानत्वम्। दहरोऽस्मिन् अन्तर आकाशः इत्येवं रूपेण तत्र आकाशशब्दवाच्यत्वमेव प्रोक्तम्। अत्र तु आकाशे शयानम् इत्येवं रूपेण उपपादनं करोति। एवं तस्य रूपं भिन्नं। तद्दहराकाशम् इदं तु आकाशे शयानं। तदाकाशं भूताकाशं वा भवतु दहराकाशं वा भवतु किमपि चिन्ता नास्ति, परन्तु आकाशे शयानम् इति। तस्मिन् रूपं भिन्नमभूत्। रूपभेदाच्च विद्या भिन्ना इत्येवं रूपेण प्राप्ते ब्रूमः। तत्र वाजसनेयी शाखायाम् आकाशशयानस्य दिव्यमूर्तेः परमात्मनः चिदाकाशशरीरते। आकाशे शयानमित्युक्तं चेत् आकाशे शयानं तत् परं ब्रह्म यद् वर्तते तत् परं ब्रह्म आकाशशरीरमेव। आकाशशरीरम् आकाशे शयानम् उभयं समानं। नाम कोऽर्थः आकाशे शयानः आकाशमेव शरीररूपेण उपादाय विद्यमानः भवति। किमर्थमिति चेत् परमपुरुषस्य कृते यस्य आकाशशरीरं यस्य पृथिवीशरीरं यस्य तेजश्शरीरम् इत्यादिरूपेण निखिलं जगत् तत्कृते शरीररूपेण उपपादितम्। अतः आकाशे शयानमिति वा दहरः आकाशः इत्येवं रूपेण उच्यमानः वा भवतु उभयमपि भिन्नविषयकं नास्ति। उपपाद्यमानरूपं भिन्नं, परन्तु प्रतिपाद्यमानं वस्तु तु एकमेव। अत्र आकाशशरीरविशिष्टत्वेन रूपेण प्रोक्तं, तत्र चिदाकाशत्वेन रूपेणैव प्रोक्तं। दहराकाशः दहरशब्दवाच्यं तत् चिदाकाशं चिन्मयम् आकाशशब्दवाच्यं तत्परं ब्रह्म। अतः आकाशशब्दवाच्यमपि तदेव। आकाशे शयानम् इत्युच्यमानं किं भवति इति चेत् आकाशशरीरकं परं ब्रह्म इत्येवं रूपेण उच्यमानं भवति। अतः उभयम् एकविषयकमेव, परन्तु प्रश्ने रूपभेदः दृश्यते इति कृत्वा जिज्ञासा जायते, आशंका जायते इत्यर्थः। अतः स्पष्टयति तत्र वाजसनेयी शाखायाम् आकाशशयानस्य दिव्यमूर्तेः परमात्मनः चिदाकाशशरीरतया कुत्र प्रोक्तं यस्य आकाशशरीरम् इति श्रुतत्वात् इतरत्र छान्दोग्ये शरीरशरीरिणोः अभेदविवक्षन्यायताः आकाशरूपत्वेनैव श्रुतं चिदाकाशशरीरं दहरोऽस्मिन् अन्तर आकाशः इत्येवं रूपेणैव प्रोक्तम्। आकाशः एव तत्र परं ब्रह्म, दहराकाशः एव परं ब्रह्म। अत्र आकाशे शयानं चिदाकाशशरीरम् इत्येवं रूपेण
तत्र उच्यमानं यथा अस्मिन् देहे शयानम् इत्येवं रूपेण उच्यते खलु तद्वत् इत्यर्थः इति नाम एतत् शरीरकम् इत्यर्थः परं ब्रह्म इति आकाशरूपतया श्रुतत्वात् पुण्डरीकायतनादिभ्यः विद्यैक्यमेव अतः उभयत्रापि आयतनं पुण्डरीकायतनम् इत्यादिकम् उच्यते अन्तः विद्यमानमिति अतः तत्सर्वं तु समानरूपेण विद्यमानत्वात् इदम् अनयोः द्वयोः अपि दहरविद्यात्वमेव विद्यैक्यमेव विद्याभेदः नास्ति अत्र अतः सत्यकामादिगुणजातं तदानीं किं कर्तव्यं तत्र प्रोक्तं सत्यकामः सत्यसङ्कल्पः इत्यादि अस्ति खलु विजरो विमृत्युर्विशोको विजिगत्सः इत्यादि गुणाष्टकरूप गुणाः धर्माः ते अत्र उपसंहार्याः अत्र प्रोक्ताः आधिपत्यादयः सर्वाधिपतित्वं सर्वस्य नियन्तृत्वं सर्वस्य ईशितृत्वं सर्वस्य प्रशासितृत्वम् इत्यादयः गुणाः तत्र उपसंहार्याः अतः उभयत्रापि गुणोपसंहारः अपि कार्यः इत्यर्थः सर्वत्र उपसंहार्यं छान्दोग्यगत अपहतपात्मत्वादयो वादिशाखागतः वशित्वादयश्च सर्वे एते गुणाः दहरविद्यायां तत्र अत्र उभयत्रापि दिव्यमनोहरमङ्गलमूर्तेः नारायणस्य तस्य दहरशब्दवाच्यस्य दहरे आकाशे शयानः इत्येवं रूपेण वाच्यस्य च उभयस्यापि परब्रह्मतत्त्वस्य नारायणस्य कृते एते गुणाः उभयत्रापि समानतः अनुसन्धेयाः एव इति कामात् इतरत्र तत्र च आयतनादिभ्यः इतरत्र तत्र च उभयत्रापि एतेषां गुणानां ग्रहणम् उपसंहारादिकं कार्यमेव इत्यर्थः इति कामादीतरत्र तत्र चायतनादिभ्यः इति एकसूत्रात्मकमिदं कामाद्यधिकरणं ननु इति आक्षेपं कृत्वा तदाधारेण आधाराधिकरणम् आरभ्यते तत् अग्रिमे वर्गे आलोकयामः जय श्री स्वामिनारायण जय श्री स्वामिनारायण।